श्रीरामस्य समस्या। शिवपत्तने श्रीरामः नाम कश्चन प्रसिद्धः वस्त्रवणिक् आसीत्। तस्य अनुरूपा अनुकूला च पत्नी, सुन्दरी पुत्री, युवकः पुत्रः च आसन्। श्रीरामः स्वपुत्रीं पार्श्वग्रामस्थस्य धान्यवणिजः शेषगिरेः पुत्राय दत्त्वा विवाहं निर्वर्तितवान् आसीत्। अनन्तरं सः स्वस्य वाणिज्यस्य भारं पुत्राय राधारमणाय अर्पितवान्। पुत्री तु पतिगृहे सुखेन वसति स्म। पुत्रः वाणिज्यभारं निर्वहति स्म। तदा श्रीरामः किं कुर्यात्? सुखेन चिन्तां विना कालं यापयेत् किल? किन्तु सः तथा न कृतवान्। गृहे एकस्मिन् प्रकोष्ठे उपविशन् सर्वदा त्रस्तः इव उपरि छदिं पश्यति स्म। क्रमेण तस्य निद्राहाराः अपि न्यूनाः अभवन्। भोजनम् अपि त्यक्तवान् सः। रात्रौ अपि निद्राम् अकृत्वा स्वयं किमपि स्वगतं वदति स्म। यदि पत्नी वा पुत्रो वा सम्भाषितुं प्रयत्नं कुरुतः तर्हि सः क्रुध्यति स्म। श्रीरामस्य एतां परिस्थितिं दृष्ट्वा तस्य पत्नी अतीव विषण्णा अभवत्। तं परिक्षिप्तुम् अनेकान् वैद्यान् अपि आनायितवती सा। वैद्याः तु सर्वविधपरीक्षाः कृत्वा कोऽपि रोगः नास्ति एतस्य, आरोग्यं सम्यक् अस्ति इति उक्तवन्तः। तदा तस्य पत्नी चिन्तितवती, पिशाचानां पीडा स्यात् एषा इति। अतः सा मान्त्रिकान् आनाय्य सायकं रक्षणबन्धकं च धारितवती। परन्तु ततः अपि किमपि प्रयोजनं न अभवत्। श्रीरामस्य अस्वास्थ्यं यथा पूर्वम् अनुवर्तते स्म। अथ कदाचित् तीर्थयात्रां समाप्य आगतः पुत्र्याः श्वशुरः शेषगिरिः तस्य योगक्षेमादिकम् अपृच्छत्। तदा श्रीरामस्य पत्नी अश्रुपूर्णनेत्रा सती रुदती, भ्रातः, भवतः बन्धुः एषः येषु दिनेषु विचित्रतया व्यवहरति। अनारोग्येण बाधितः अस्ति एषः। यदा वयम् एतं ग्रामम् आगताः तदा एषः मम पतिः वस्त्रबन्धं शिरसि स्थापयित्वा प्रतिग्रामं गत्वा वाणिज्यं करोति स्म। वयं सर्वे अपि लघुगृहे वसामः स्म। तथापि तानि दिनानि सुखमयानि आसन्। इदानीं सौभाग्येन सर्वम् अस्ति। वस्त्राणां बृहत् आपणः एव अस्ति। पुत्रः वाणिज्ये कुशलः अस्ति। पुत्री अपि भवतः गृहे सुखेन वसति। अतः एतेन निश्चिन्ततया भवितव्यम् आसीत्। किन्तु एषः सर्वदा विषण्णतया तिष्ठति इति उक्तवती। श्रीरामस्य दुरवस्थां विवृतवती च। एतत् सर्वं श्रुत्वा शेषगिरिः किञ्चित् आलोच्य उक्तवान्, किमपि न भवति भोः, चिन्ता मास्तु। भवतां ग्रहगतिः सम्यक् न स्यात्। किञ्चित् कालानन्तरं सर्वं सम्यक् भविष्यति। मम अपि विश्वासः अस्ति यत् भवतां गृहस्थितिः यथा पूर्वं सम्यक् भविष्यति इति। अतः सधैर्यं स्थातव्यम् इति उक्त्वा स्वनगरं गतवान्। 10-15 दिनानन्तरम् एकस्मिन् दिने प्राप्तः एव श्रीरामस्य पुत्री स्ववस्तूनि स्वीकृत्य गृहम् आगतवती। तां दृष्ट्वा सर्वे अपि व्याकुलिताः अभवन्। माता तु, कः विषयः वत्से, भवती किमर्थम् आगतवती? पत्या सह कलहं कृतवती वा इति आतङ्कमिश्रितस्वरेण पृष्टवती। तदा पुत्री दुःखेन
अम्बा, भवत्याः जामातुः विषये किं वा वदामि। वाणिज्ये महतीं हानिम् अनुभूय चिन्ताक्रान्तः सः ऋणदातृभ्यः भीतः सन् गृहं त्यक्त्वा पलायितः। अपि च सन्न्यासं स्वीकरोमि, पुनः न आगमिष्यामि इत्यपि पत्रं विलिख्य गतवान् अस्ति इति उक्तवती। एतत् सर्वं प्रकोष्ठस्थः श्रीरामः अपि श्रुतवान्। कोपेन दन्तान् कटकटीकुर्वन् सः बहिः आगतः। पुत्रीमुद्दिश्य, एतत् सर्वं दृष्ट्वा अपि भवत्याः श्वशुरः कथं तूष्णीं तिष्ठति इति पृष्टवान्। कस्मैचित् अपि मुखं न दर्शयामि इति वदन् सः मुखम् आच्छाद्य तिष्ठति इति उक्त्वा पुत्री पुनः पुनः रोदनं कृतवती। तद्दृष्ट्वा श्रीरामः, वत्से, रोदनं न करोतु, सः शेषगिरेः पुत्रः यत्र कुत्रापि वा भवतु, कथञ्चित् तम् अन्विष्य एव आगमिष्यामि इति उक्त्वा छत्रं स्वीकृत्य बन्धोः गृहं प्रति प्रस्थितः एव। शेषगिरेः गृहं गतः श्रीरामः उच्चैः शेषगिरिम् आहूतवान्। तदा शेषगिरिः बहिः आगतवान्। तं दृष्ट्वा गाढं गृहीतवान् श्रीरामः उक्तवान्, मम पुत्र्या यदुक्तं तत् सत्यं किम्? अग्रे किं करणीयम् इति चिन्तयतु। केवलं मुखम् आच्छाद्य स्थीयते चेत् किं वा प्रयोजनम्? आगच्छतु, आवाम् उभौ अपि गत्वा तम् अन्विष्य आनयाव इति। ततः द्वौ अपि तस्मिन् नगरे सर्वत्र मठेषु आश्रमेषु च अन्विष्य अन्ते कस्यचित् मठस्य समीपे एकं सन्न्यासिनं दृष्टवन्तौ। सः एव श्रीरामस्य जामाता आसीत्। शेषगिरिः स्वपुत्रम् उद्दिश्य यावत् किमपि वक्तुम् उद्युक्तः तावता श्रीरामः, भोः जामातृमहोदय, आश्रमाः मठाः च विरक्तानां कृते सन्ति, न तु वाणिज्ये हानिः अनुभूतवतां कृते। लाभः हानिः च वाणिज्ये नितरां सहजः। आगच्छतु, अहम् एव भवते वाणिज्यार्थं धनं ददामि। ऋणम् इत्येव तद् भावयतु कामम्। पत्नीं गृहं च कदापि न परित्यजतु इति उक्त्वा तस्य दुःखम् अपनीय तेन शेषगिरिणा च सह स्वनगरम् आगच्छत्। पतिं विरक्तवेषेणापि आगतं दृष्ट्वा लक्ष्मीः सन्तोषं प्राप्तवती। श्रीरामः उभयोः कृते अपि नूतनवस्त्राणि दत्तवान्। शेषगिरेः हस्ते 25,000 रूप्यकाणि निक्षिप्य अवदत्, शेषगिरे, भवतः पुत्रः पुनः नूतनतया धान्यवाणिज्यं करोतु। अहं साहाय्यं करोमि, भवान् अपि साहाय्यं करोतु। विना कार्यं गृहे स्थित्वा न कोऽपि लाभः। अतः उभौ अपि मिलित्वा तस्य साहाय्यं करवाव इति। तदा शेषगिरिः हसन् अवदत्, वस्तुतः मम पुत्रः वाणिज्ये हानिं न अनुभूतवान्। भवान् स्वस्य वाणिज्यस्य भारं पुत्राय अर्पयित्वा तूष्णीं त्रस्तः इव गृहे एव तिष्ठति स्म। अतः अहं मम पुत्रः च मिलित्वा एतत् नाटकं कृतवन्तौ। भवतः धनं स्वीकरोतु, भवान् बहिः गत्वा किमपि कार्यं करोतु, अन्यथा भवान् आलस्येन रोगग्रस्तः इव दृश्यते इति उक्त्वा पुत्रेण स्नुषया च सह स्वनगरं गतवान्। कथा समाप्ता।